अथ तृतीयोऽध्यायः ओमाशुः शिशानो वृषभो न भीमो गणागणः शोभणशरघणीनां संक्रन्दनो निमिख एकवीरः शतकं सेना अजयत् साकम् इन्द्रः संक्रन्दनेना निमिखेण जिष्णुना जुत्कारेण दुश्च्यवनेन धृष्णुना तदिन्द्रेण जयत तत्सह द्वञ्जुदो नर इकुहस्तेन वृष्णा स इकुहस्तैः स निखङ्गिभिर्वशी सगुं सृष्टा स युध इन्द्रो गणेन सगुं सृष्टति सोमपा बाहू शर्द्रुग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोहामितराम् अपबाधमानः प्रवंसेनाः प्रमृणो जुदा जयन्नस्माकमेद्य वितारथानां बलविघ्नायस्तवीरः प्रवीरः सहस्वान् बाजी सहमानौग्रह अभिवीरो अभिषत्वा सहोजा चैत्रमिन्द्ररथमातिष्ठगोवित गोत्रभिदं गोविदं वज्रबाहुं जयन्तमज्मप्रमृणं तमोजसा इमगुंस जाता अनुवीरयध्वमिन्द्रगुंसकायो अनुसगुंरभध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दिश्चवनः प्रतनाखाड्युद्योऽस्माकगुंसेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा जग्नः पुर एतु सोमः देवसेना नाम विभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुताकुशर्द उग्रम् महामनसाम्भुवनच्यवानां गोखो देवानां जयतामुदस्तात् उद्धरे खयमगवन्नायुधान्युत्सत्त्वनां मामकानां मनागुसि उद्वृत्रहं वाजिनां वाचिनां युद्रथानां जयतां जन्तु गोखाः अस्माकमिन्द्रः समृते कुद्वजे क्वस्माकं जायिखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तस्मादेवा अवताहवेखु अमीखाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्ये परेहि अभिप्रेहि निर्दहरत्सु शोकैरन्धेनामित्र